शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतश्चार्तेषु विघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वरः सद्यो हृद्यवरुध्यते द्रगतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकुमुगामृतद्रवसंयुतं पिबद भागपदं रसमालयं मुहुरहो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेदमवेदकृत्यं द्वैपायनो विरगगाधर आजुगाव पुत्रेति तन्मयदया तरवो विनेदूतं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघमध्यात्मदीपमतितीर्षितां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं रक्षयति गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैः सवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म बाददां पुरतो मम भूतैर्महर्भिर्ययिमा पुरो विभु निर्माय शेदे यदमुषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्र विनाशाय श्रीकृष्णाय वयं नमः अथ द्वितीयोऽध्यायः नारद उवाच प्रातर्येवं विनिहते हरिणा क्रोडमूर्तिना हिरण्यकशिपुराजन् पर्यदप्यदृशाशुजा आहचेदं दृशा कूर्णका सन्दष्टदशनक्षतः कोपोज्वलद्भ्यां चक्षुर्भां निरीक्षन् धूम्रबम्बरं कराळदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत् भो भो दानवदैतेय द्विमूर्धं स्त्रक्षशम्बर शतबाहो हयग्रीव नमुजे वाग इहुल्वल विप्रचित्ते मम भज पुलोमन् शकुनादयः शृणुतानन्दरं सर्वे क्रियतामाशु माचिरम् सप्तर्षैर्यातिदक्षुद्यैर्भ्राता मे दयितः सुहृत् पार्ष्णिग्राहेण हरिणा सामेनोऽप्यबधावनैः तस्य त्यक्तस्वभावस्य कृणेर्मायावनौकसः भजन्तं भजमानस्य बालस्येवास्तिरात्मनः मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयेषे भ्रातरं मे गदव्यदः तस्मिन् कूडे हिते नष्टे कृतमूले वनस्पदौ विडपा इव शुष्यन्ति विष्णुप्राणादिवौकसः तावद्यादभुवं यूयं विप्रक्षत्रः समेधितां सुदद्यध्वं तपो यज्ञः स्याद्यायत्प्रददानिनः विष्णोर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान् देवेशैर्पितृभूनानां धर्मस्य च परायणं यत्र यत्र द्विजा गावो वेदा वर्णाश्रमा क्रियाः तं तं जनपदं याद सन्दीवयदभृच्छद इति ते भर्तृनिर्देशम् आदाय शिरसा धृताः तदा प्रजानं गदनं विदधु गदनप्रियाः पुरग्रामव्रजोद्यान क्षेत्रारामाश्रमागरान् केडक्कडवर्कडकोशश्च ददगु पत्तनानि च केचित् कनित्रैर्बिबिदुः
सेतुप्रागारगोपुरान् आजीव्यंश्चिदुर्वृक्षान् केचित् परशुपाणयः प्रादर्हः शरणान्यन्ये प्रजानाञ्जलिदोन्मुखैः एवं विप्रकृते लोके दैत्येन्द्रानुच्चरैर्मुहुः दिवं देवा परित्यज्य भुवि चेरुरलक्षिताः हिरण्यकशिपुर्भ्रातुः सम्भरे तस्य दुःखितः कृत्वा कडोदरादीनि भ्रातृपुत्रान् सान्त्वयत् शकुनीं शम्बरं दृष्टं भूतसन्तापनं मृगं कालनाभं महानाभं हरिश्मश्रुमदोत्कचं तन्मातरं वृषाभानुं दिदिं च जननीं गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बा बब्धे वधूः पुत्रा वीरं महार्कदशोजितुं रिपोरभिमुखे श्लाघ्यः शूराणां वद ईस्पितः भूतानामिह संवासः प्रभायामिव सुव्रते दैवेरग्नैकत्र नीदान् अमुन्नीदानां स्वकर्मभिः नित्य आत्मा व्ययशुद्धः सर्वगः सर्ववित्परः दत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान् यदाभसा प्रचलदा तरवोऽपि जला इव चक्षुषा भ्राम्यमाणेन दृश्यते जलधीव भूः एवं गुणैर्भ्राम्यमाणे मनस्य विगलपुमान् याति तत्सामृतां भद्रे यलिङ्गो लिङ्गवानिव एषकात्मविपर्यासो यलिङ्गे लिङ्गभावना एष प्रिया प्रियैरोगो विगोगः कर्म संस्मृतिः सम्भवश्च विनाशश्च शोकश्च विविधस्मृतः अविवेकश्च छिन्दा च विवेकात् हृदिरेव च अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत उशीनर्येष्वभूद्राजा सुयज्ञ इति विश्रुतः सप्तनैर्हृदयो युद्धे नादयस्तमुपासद विशीर्णरत्नकवचं विभ्रष्टाभरणस्रजं शरन्निर्भिन्नहृदयं शयाननमसृगाविलं प्रकीर्णकेशं त्वत्साक्षं रवसारष्टदच्छदं रजःकुण्डमुकाम्बोजं छिन्नायुधभुजं हृदे उशीनरेन्द्रं विधिना तदा कृतं पदिं महिष्य प्रसमीक्ष्य दुःखिताः अदास्मनादेदि करैरुगो भृशं कनन्दो मुहुस्तत्पदयोरुपापदन् रुदत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अस्रैकुजकुङ्कुमारुणैः विस्रस्तकेशाभरणाशुजं नृणां सृज्यन्त्य आक्रन्दया विलेपिरे अगो विधात्रा करुणेन न प्रभो भवां प्रणीतो दृगगोचरां दशाम् उशीनरारामसि वृत्तिदः पुरा कृतोऽधुना येन शुजां विवर्धनकां त्वया कृतज्ञेन वयं महीपदे कथं विनास्यामः सुहृते मनेन ते तत्रायुरानं तव वीरपादयोः शुश्रूषतीनां दिश यत्र नास्यसि एवं विलपदीनां वै परिगृह्य मृदं पदिम् अनिच्छदीनां निर्हारम् अर्कोस्तं संन्यवर्तत तत्र कप्रेतबन्धूनाम् आश्रित्य परिदेविदम् आहतान् बालको भूत्वा यमः स्वयमुपागतः यम उवाच अहो ममीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अभिशोचन्त्य पार्थम् अहो वयं धन्यतमाय तत्र त्यक्ता पितृभ्यां न विचिन्तयामः अभक्ष्यमाणा अबला मृगादिभिः सरक्षिता रक्षति योगि गर्भे य इच्छयेष सृजिदिदमव्ययो य एव रक्षत्यवलुम्बदे पचयः तस्याबला क्रीडनमाहुरीषितु चराचरं निग्रहः सङ्ग्रहे प्रभुः पदिच्युतं तिष्ठति तिष्ठरक्षितं गृहे स्थितं तद्विगतं विनश्यति जीवत्यनादोऽपि तदीक्षितो वने गृहेऽपि गुप्तास्य कथो न जीवति भूतानि दैस्तैर्निजयोनिकर्मभिर्भवन्ति कालेन भवन्ति सर्वशः न तत्र आत्मा प्रकृतापभिस्थितः तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं
यदा पृथक् भौतिकमीयते गृहं यदौगकै पार्थिवदै सजर्जनः कालेन जातो विकृतो विनश्यति यदा नलो दारुषु भिन्नयीयते यदा निरोधे गत पृथक् स्थितः यदा नभः सर्वगतं न सज्जते तदा पुमान् सर्वगुणाश्रयपरः सुयज्ञो सन्वयं चेदे मूढायनुयमनुषो जद यश्रोतायोऽनुभक्तेः स न दृश्येत कर्किचित् न श्रोतानानुभक्तायं मुख्योऽप्यत्र महानसुः यस्त्विहेन्द्रियवानात्मा स चान्यप्राणदेहयोगो भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभुः भजत्युत्सृजति हन्य तच्चापि स्वेन तेजसाम् यावलिङ्गान् विदोह्यात्मा तावत् कर्म निबन्धनं ततो विपर्ययक्लेशो मायायोगोऽनुवर्तते विददाभिनिवेशोऽयं यद्गुणेष्वर्थगृद्ध्वजः यदा मनोरथस्वप्नः सर्वमैन्द्रियकं मृषा अदनित्यमनित्वं वा नेहक्षोञ्चति तत्विदः नान्यदा शक्यते कर्तुं स्वभावशोचतामिति लुब्धगो विपिने कश्चित् पक्षिणां निर्मितोऽन्धकः विदत्य जालं विदधे तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरस्तम् अदृश्यत तयो कुलिङ्गी सहसा लुब्धकेन प्रलोभितां सा सज्जशिरस्तन्द्यां महिषी कालयन्द्रिता कुलिङ्गस्तां तदा पन्नां निरीक्ष्य भृशदुःखितः स्नेहादकल्पकृपणः कृपणां पर्यदेवयत् अहो अगुरणो देवक स्त्रिया करुणया विभुः कृवणं मानुषो जन्द्या हीनया किं करिष्यति कामं नयतु मां देवक किमर्थेनात्मनो हि मे दिनेन जीविता दुःखम् अनेन विदुरायुषा कथं त्वजादपक्षांस्तान् मातृहीनान् बिभर्म्यहं मन्दभाग्या प्रतीक्षन्ते नीडे मे मातरं प्रजागा एवं कुलिङ्गं विलबन्धमारात् प्रिया वियोगादुरमश्रुकण्डं स एव तं शान्कुनुकिनकर्षरेण विव्याधकालप्रहितो विलीनः एवं यूयमपश्यन्त्य आत्मापायमबुद्धयः नैनं प्राप्स्यत सौदन्त्यः पदिं वर्षशतैरपि हिरण्यकशिपुरुवाच बालम् एवं प्रवदति सर्वे विस्मितचेतसः नादयो मे निरे सर्वम् अनित्यमययोदिदम् यमत् एतदुपाकाय तत्रैवान्तरदीयत नादयोभिः सुयज्ञस्य चक्रुर्यत्सापरायिकम् तदशोचतमायूयं परं चात्मानमेव च क आत्मा कपरो वात्र स्वीयभारप्यव एव वा स्वपराभिनिवेशेन विना ज्ञानेन देहिनां नारद उवाच इति दद्यपदेर्वाक्यं दिदिराकर्ण्य सस्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तस्कन्धे दिदिशोकापनयनं नाम द्वितीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।